नमो नमः। अहम् एसएन सुदर्शन अस्मि। भवतां सर्वेषां नूतनवर्षस्य शुभेच्छा। मम पूर्णनाम सुदर्शन शेषाद्रि नागराजन अस्ति, परन्तु अनेक आवेदनपत्रे षोडश किंवा सप्तादश अक्षरस्य अधिकं जग नास्ति। तत्कारणम् अहं लघु कृतवान् एसएन सुदर्शन। अहं महाराष्ट्रराज्यस्य पुणेनगरस्य समीपे पिंपरी चिंचवाड़नगरे निवसामि। अहम् एक संख्यात्र कार्यालये शिक्षण अभिवृद्धि अधिकारी अस्मि, इत्युक्ते लर्निंग एंड डेवलपमेंट मैनेजर अस्मि। मम गृहस्य समीपे विशेषाणि अस्ति। एकं ज्ञानेश्वर महाराजस्य संजीवन समाधि आळंदी नगरे, एवं तुकाराम महाराजस्य जन्मस्थानं देहु। अहम् अद्वैत वेदांत वारकरी संप्रदाय च अनुसंधानं करोमि, इत्युक्ते रिसर्चर अस्मि, रिसर्च करोमि। मम गुरु अस्माकं गुरु तस्य नाम श्री हरिभक्ति पारायण सुभाष महाराज गेटे अस्ति। अहम् श्री गेटे महाराज समीपे पठनं करोमि, पठामि। आवाम ज्ञानेश्वर महाराजस्य साहित्यस्य आंग्लेय भाषे अनुवादं कूर्वः, एवं एक पुस्तकम् अपि लिखितवन्तः, प्रकाशनम् अपि कृतवन्तः, अमेज़ॉन मध्ये अस्ति। तत् पुस्तकस्य नाम पसायदान, द यूनिवर्सल प्रेयर ऑफ ज्ञानेश्वर महाराज। भवान सर्च भवान भवति सर्च करोतु एवं ऑर्डर करोतु। अहम् कर्नाटक संगीतस्य गायकः अपि अस्मि। कारणं मम जनन्याः स्वर्गीय जनन्याः नाम जयश्रीचारी अस्ति। सा संत श्री त्यागराजस्य स्वामी त्यागराजस्य कीर्तन्याः विदुषी आसीत्। मम स्वपरिचयं समाप्तं। धन्यवादः।